शक्तिः इति पदार्थः शक्तेः पदार्थान्तरत्वं स्वीक्रियते प्रायः सर्वैः दार्शनिकैः नैयायिकाः न स्वीकुर्वन्ति किं पुनः शक्तिकल्पनां विना नोपपद्यते तत्र पूर्वं पंक्तिरस्ति एतेन बीजादिषु अंकुरजननशक्तिकल्पना व्याख्याता बीजादिषु अंकुरजननशक्तिकल्पना बीजे अंकुरजननशक्तिः वर्तते कल्प्यते मृदि घटजननशक्तिः कल्प्यते मृदि घटजननशक्तिः कल्प्यते तत्र उच्यते किं पुनः शक्तिकल्पना विना नोपपद्यते शक्तिः कल्पनीया इति भवता उच्यते शक्तिः न कल्प्यते चेत् किं नोपपद्यते बहिर्भावः न कल्प्यते चेत् जीवतो इति उच्यते किल तद्वत् किं नोपपद्यते इति चेत् बीजादिषु सत्सु अंकुराद्युत्पत्तिदर्शनात् असत्सु च अदर्शनात् सुलभतया उच्यते बीजं बीजं नास्ति चेत् अंकुरो न जायते तदेव बीजादीनां मध्ये ध्वनिः नागच्छति ध्वनिर्नागच्छति वा अधुना आगच्छति मध्ये विच्छेदः एवं बीजादीनाम् अंकुरादिकारणत्वम् अवगम्यते बीजादिकम् अस्ति चेत् अंकुरो जायते बीजादिकं नास्ति चेत् अंकुरादिकं न जायते अतः बीजादिषु शास्त्रजननशक्तिः कल्पनीया इति सत्स्वपि बीजेषु मूषिकाघ्रातेषु अंकुरानुत्पत्तेः अकारणत्वं प्रतिभासते तत्र परस्पर प्रतिघाति प्रमाणद्वयं यदि भवति तदा अर्थापत्तिः प्रवर्तते अर्थापत्तिः इति या प्रमितिः सा प्रमितिः प्रमाणविरोधमूलिका प्रमाणविरोधेन प्रमाणयोः विरोधः भवति चेत् अत्र पश्यतु बीजादिषु सत्सु अंकुरादिः जायते बीजादिषु असत्सु अंकुरादिः न जायते इदं तु अनुभवसिद्धं प्रत्यक्षसिद्धं तथैव मूषिकाघ्रात बीजेषु अंकुरः न जायते तर्हि अंकुरः अस्ति बीजम् अस्ति चेत् अंकुरो जायते तदपि प्रमाणसिद्धं मूषिकाघ्रात बीजेषु अंकुरः न जायते तर्हि कारणत्व अकारणत्वयोर्विरोधः एकेन प्रमाणेन कारणत्वं ज्ञायते अपरेण प्रमाणेन अकारणत्वं ज्ञायते तर्हि अयं विरोधः कारणत्व अकारणत्वयोर्विरोधः शक्तिकल्पनया कथम् इति चेत् शक्तिः इति काचन वर्तते शक्तिमत् बीजं कारणं शक्तिः नष्टा चेत् न कारणम् अतः एतदपेक्षयापि अतिरिक्ता काचन शक्तिः अस्ति इति ज्ञायते एतदपेक्षयापि अतिरिक्ता काचन शक्तिः अस्ति इति ज्ञायते नूनमस्ति किमपि रूपं यद्भावात् कदाचित् अंकुरोत्पत्तिः यस्य च मूषिकाघ्राणेन नाशात् कदाचित् अनुत्पत्तिरिति कल्प्यते अत्र शक्तिः कश्चन पदार्थः स्वीकर्तव्यः इति पश्यतु जीवन् देवदत्तः गृहे अनवस्थितः गृहे अनवस्थानं जीवत्वम् अनयोर्विरोधः गृहे अनवस्थानं जीवत्वम् अनयोर्विरोधः तत्र सोऽयं कारणत्व अकारणत्वयोर्विरोधः शक्तिकल्पनया समाधीयते इति नूनमस्ति अतीन्द्रियमपि रूपं यद्भावात् कदाचित् अंकुरोत्पत्तिः यस्य च मूषिकाघ्राणेन नाशात् कदाचित् अनुत्पत्तिरिति कल्प्यते ज्ञातं तदुपरि पूर्वपक्षः घ्राणाभावोऽपि अंकुरस्य कारणम् अंकुरस्य बीजं कारणं तथा घ्राणाभावः कारणं घ्राणाभावः नाम तस्य घ्राणम् इति क्रिया शब्दः घ्राणम् आघ्राणं तदभावः कारणं नैयायिकाः तथैव वदन्ति किल आघ्राणं प्रतिबन्धकम् आघ्राणाभावः कारणं प्रतिबन्धकाभावविधया कारणं मणिः प्रतिबन्धकः दाहं प्रति मण्यभावः कारणं वदन्ति किल नैयायिकाः तदेव अत्र स्थापयति मतम्
घ्राणे च सति तदभावादेव अनुत्पत्ति उपपत्तेः यदि घ्राणं भवति आघ्राणं भवति तदानीं तदभावादेव घ्राणाभावाभावादेव अनुत्पत्ति उपपत्तेः अलम शक्तिकल्पनया अलम घ्राणक्रियायाः क्षणिकत्वात् उत्तरकालं तदभावे सत्यपि तत्र मूषकेण घ्राणं कृतम् अनन्तरं मूषकः अन्यत् कार्यं कर्तुं गतवान् तस्य बहूनि कार्याणि भवन्ति किल गतवान् घ्राणं नष्टं घ्राणं तु क्रिया क्षणिकक्रिया सा क्रिया नष्टा इति कृत्वा उत्तरकालं तदभावे सत्यपि अंकुर अनुत्पत्तेः उत्तरकालं तदभावे सत्यपि अंकुर अनुत्पत्तेः तदभावः अस्ति चेदपि अंकुरः न जायते प्रागभावः कारणं न प्रध्वंसाभाव इति चेत् कारणं प्रध्वंसाभावः न कारणम् अयम् आशयः घ्राणं तावत् क्षणिकम् उत्तरकालं घ्राणध्वंसः वर्तते घ्राणाभावः वर्तते अंकुरः न ध्वंसरूपः अभावः न कारणं प्रागभावरूप अभावः एव कारणं मूषिका घ्राणात् प्राक् तदस्ति मूषिका घ्राणात् प्राक् तदस्ति इति चेत् न अभावत्व अविशेषात् प्रागभावः अपि अभावः किल ध्वंसोऽपि अभावः किल घ्राण प्रागभावः कारणं घ्राणध्वंसो न कारणम् इति कथं वक्तुं शक्यते न हि प्रागभाव ध्वंसाभावयोः प्रागूर्ध्वकाल भेदं मुक्त्वा किञ्चिदपि रूपवैलक्षण्यम् अस्ति एते ग्रन्थकाराः बहु सुलभतया कदाचित् प्रतिपादयन्ति एतादृशस्थलेषु प्रागभावस्य ध्वंसस्य को भेदः प्रागभावः पूर्वमस्ति ध्वंसः अनन्तरमस्ति एतदपेक्षया उभयोः वैलक्षण्यं किम् अस्ति तत्र गृहे सेवकः अस्ति कश्चन द्वारे स्थित्वा सेवां करोति अन्यः अन्तः गत्वा सेवां करोति अनयोः कः भेदः सेवकत्वमेव अस्ति अन्तःस्थत्वं बहिष् अयमेव भेदः उभावपि सेवकावेव इति प्रागभावस्य प्रध्वंसाभावात् विलक्षणमस्ति रूपम् इति चेत् तत्र वदति न घ्राण प्रागभावः एव कारणं घ्राणध्वंसः न कारणम् अस्मिन् घ्राण प्रागभावे घ्राणध्वंसापेक्षया किंचित् रूपं विलक्षणं वर्तते इति चेत् तर्हि तत् कल्प्यं भवता तच्च कल्प्यं किं कल्प्यं घ्राणप्रागभावे किंचित् वैलक्षण्यं कल्प्यते अर्थापत्तिः किल घ्राणप्रागभावे किंचित् वैलक्षण्यं कल्प्यते चेत् तच्च वैलक्षण्यं किमर्थं कस्मिंश्चित् अभावे कल्प्यते तच्च वैलक्षण्यं अंकुरजननानुकूलं वैलक्षण्यं घ्राणप्रागभावे न कल्प्यतां बीजे एव कल्प्यतां तदेव वैलक्षण्यं शक्तिरित्युच्यते साक्षात् अंकुर कारणत्वात् तत्रैव कल्पयितुं युक्तं साक्षात् अंकुर कारणं बीजं बीजे एव तत् वैलक्षण्यं कल्प्यताम् एवं यागादेः अपूर्व स्वर्गादि साधन शक्ति कल्पनम् ऊहनीयम् यागादेरपि अपूर्व कल्पन स्वर्ग साधन यागादेः अपूर्वं तावत् शक्ति विशेषः अपूर्वाख्य स्वर्गादि साधन शक्ति अथवा अपूर्व स्वर्ग साधन शक्ति यागे कल्पनीय लोक विलक्षणा शक्ति कथं पुनः इतः परं प्रश्नः यागे शक्ति याग शक्ति अपूर्वम् इत्युच्यते शक्तिमत् कारणमिति एतेषाम् अभिप्रायः तत्र केचित् तत्र सन्ति च अहं वदामि इदं तावत् श्रीभाष्ये वर्तते शास्त्रयोनित्वाधिकरणे शक्तिमत् यागः कारणम् इति तत्र पूर्वपक्षग्रन्थे वर्तते शक्तिरिति शब्दः अपूर्वस्य विषये वर्तते उदयनाचार्यैः तथैव प्रयुक्तमस्ति अत्र प्रश्नः क्रियते शक्तिमान् यागः कारणम् इत्युक्तौ शक्ति यागः विनष्टः भवति चेत् निराधारा शक्तिः कुत्र तिष्ठति अपूर्वं किमर्थं कल्प्यते अपूर्वं स्वर्गसाधनत्वाय कल्प्यते यागस्य स्वर्गसाधनत्वाय अपूर्वं कल्प्यते शक्तिमान् यागः विनष्टः
तर्हि निराधारा शक्तिः कुत्र अवतिष्ठते इति सा वदति न निराधारा भविष्यति समाधानम् आत्माधारत्वात् आत्मनि शक्तिः वर्तते कथम् अन्यशक्तिः अन्यत्र स्यात् यागस्य शक्तिः अपूर्वम् इत्युच्यते कुत्र वर्तते इति पृष्टे आत्मनि वर्तते इत्युच्यते तत्र वदति कथं पुनः कथम् अन्यशक्तिः अन्यत्र स्यात् इति प्रश्नः समाधानं तथा अवगमात् इति अयम् अपूर्वाख्यशक्तिविशेषः आत्मनिष्ठतया अवगम्यते कल्प्यते किल इयं कल्प्यमाना शक्तिः यागस्तु आशुतरविनाशी यागः कथं तत्र कालान्तरभावी स्वर्गसाधनं स्यात् कालान्तरभावी स्वर्गसाधनं कथं स्यात् इति प्रश्नः समाधानं किम् उच्यते न यागः विनष्टः चेदपि यागस्य व्यापारः अपूर्वं वर्तते तत् फलपर्यन्तं भविष्यति इति उच्यते किल इदानीं समाधानं किं फलपर्यन्तं तत् अस्ति इति भवता उच्यते यागः विनष्टः इति स्वीक्रियते विनष्टः इति स्वीकृत्य एव फलपर्यन्तं वर्तमाना शक्तिः स्वीक्रियते चेत् यागे किल शक्तिः भवेत् इति प्रश्नः तदेव गतः कल्प्यमानम् इदम् अपूर्वं स्थिर आत्मनिष्ठत एव कल्प्यते यस्य आत्मनः भोगः भवति तर्हि तदा अवगमात् इति कथम् उच्यते तदा कल्प्यते इत्येव वक्तव्यं खलु अवगमात् इत्यस्य तत् अवगमनं कल्पना किल अवगमनं कथं कल्पनम् अवगमनं ज्ञानमेव खलु अवगमनं ज्ञानं कल्पना अपि ज्ञानमेव तत्र तथैव तद् स्वयं अवगमात् इत्यस्य तथा कल्प्यते इत्येव अर्थः नाम अवगमः इत्यस्य प्रयोगः किमर्थं कृतः इति चेत् धर्मिग्राहक प्रमाणसिद्धम् इत्यर्थः अपूर्वं येन प्रमाणेन कल्प्यते तत्प्रमाणम् अपूर्वम् आत्मनिष्ठतया अवगमयति इति अवगम इति शब्दः प्रयुक्तः कल्पनादेव इत्येव अर्थः यतः उपरि विवृणोति पश्यतु न अवश्यं स्वाश्रयैव शक्तिरिति नियमोऽस्ति शक्तिः स्वाश्रया स्वम् आश्रयः यस्याः सा स्वाश्रया शक्तिः स्वाश्रयैव इति वक्तुं न शक्यते न अवश्यं स्वाश्रयैव शक्तिरिति नियमोऽस्ति सा हि कार्यतः कल्प्यमाना यथैव कार्याय कल्पते तद्गतैव कल्प्या कार्यतः कल्प्यमाना शक्तिः यथैव कार्याय कल्पते कार्यतः शक्तिः कल्प्यते स्वर्गः भूतिः अन्यत् सर्वं भवति तदर्थं शक्तिः कल्प्यते यथा कल्प्यते तथा कल्पनीयम् अपूर्वम् यत्रैव इति अस्ति सत्यं यथा कल्प्यते चेत् फलं भवति तथा कल्पनीयं यथा कल्प्यते इत्यस्य कोऽर्थः चेत् कल्पना समये यथा कल्प्यते तथैव भविष्यति न इदम् अपूर्वं किमर्थं कल्प्यते आत्मनः फलाय कल्प्यते तर्हि आत्मगतैव शक्तिर्भवतु यत्रैव कार्याय कल्पते तत्रैव कल्प्या आत्मन्येव इदम् अपूर्वं कार्याय भवति अतः आत्मनिष्ठैव कल्प्यते सा चेयम् अपूर्वाख्य शक्तिः यागाश्रया सति यागविनाशात् न स्वर्गनिष्पत्तये पर्याप्नुयात् इति आत्माश्रया कल्प्यते स्पष्टमस्ति यागः नष्टः इदम् अपूर्वं स्वर्गार्थं कल्प्यते तर्हि आत्मनिष्ठतया स्वीक्रियते चेत् स्वर्गनिष्पत्तये पर्याप्ता भविष्यति यथा शक्तिः कार्यानमेयत्वात् यद्गतैव उपयुज्यते तत्रैव साभ्युपयतव्या स्वाश्रया अन्याश्रयापि च वेति तत्र शक्तिः कार्येण अनुमेया यद्गतैव उपयुज्यते वार्तिकं यद्गतैव उपयुज्यते आत्मगतैव शक्तिः उपयुज्यते प्रकृते अंकुरादिस्थले तु बीजगतैव उपयुज्यते तत्रैव सा अभ्युपेतव्या स्वाश्रया अन्याश्रयापि वा इति तदानीं प्रश्नः स्वाश्रया नाम बीजाश्रया कारणाश्रया
अन्याश्रय नाम कारण भिन्न आश्रय इति तत्र प्रश्नः क्रियते कथम आत्माश्रया सति यागशक्तिरिति व्यपदिश्यते आत्मनिष्ठा शक्तिः यागशक्तिः इति कथं वक्तुं शक्यते इति चेत् यागस्य हि फलसाधनत्वम् उपपादयितुं सा कल्प्यते यागस्य फलसाधनत्वम् उपपादयितुं सा कल्प्यते तावता तच्छक्तित्वं लोकेऽपि प्रसिद्धमेतत् तैलपान सामर्थ्यात् चिरवृत्तेऽपि तस्मिन् बलपुष्ट्यादिकं मध्यमे जातमिति लौकिकाः व्यवहरन्ति तत्र तैलपानं क्रियते तैलपानं नाम किं भवति कैस्टर ऑयल वा किमपि तत्र प्राचीनकाले सप्ताहे एकदिनं माता ददाति पुत्राणां तैलं ददाति पातुं तत् न पिबन्ति बहु क्लेशः भवति महद्युद्धं भवति महासंग्रामम् इति वदन्ति युद्धं भवति कथञ्चित् पाययति प्राचीनकाले आसीत् इदानीन्तनकाले वैद्याः वदन्ति इदं सर्वं मास्तु सर हम्बक् इदं सर्वं मास्तु इति तद् भवति चेत् बहु शरीरं सम्यक् आसीत् तदपि त्यक्तं तैलस्नानमपि त्यक्तं प्राचीनकाले आसीत् किल तत्र सम्यक् तैलपानं कृतवान् अयं बहुकालानन्तरं बलं पुष्टिः सर्वं जातं सः किं वदति तैलपानेन मम पुष्टिः जाता वदति वा केचन वृद्धाः एवं निर्दिश्यन्ते इदं एतेषां शरीरं कीदृशम् इति बाल्यकाले किं भुक्त्वा वर्धितम् इदं शरीरम् इति वदन्ति एवञ्च तैलपानादिकं कृतं तत्र बहुकालानन्तरं बलं पुष्टिः इत्यादिकं जातं बलं पुष्टिः इत्यादिकं शरीरधर्मः किल तत्र कथं यागदृष्टान्तत्वं कथं शरीरे तैलपानं शरीरे शक्तिः शरीरे एव बलं पुष्टिः इत्यादिकं जायते किल कथमिदम् उदाहरणम् इति चेत् मे जातम् इति वदति अद्य मे जातम् इति वदति आत्मनः इदं सर्वं जातम् इति व्यवहरति जनः लोकः एवं किल परन्तु स तु भ्रम एव खलु भ्रमः कथं न पुष्ट्यादिना अस्य तु किञ्चित् वर्तते किल शरीरे पुष्टिः भवति शरीरे पुष्टिः भवति परन्तु आत्मपुष्टिः इति कथम् आत्मनः पुष्टिः किल शरीरे पुष्टिः भवति चेदपि आत्मनः पुष्टिः भवति किल तत्र शक्यते इति वा डॉक्टर किं पृच्छति न अत्र डू यू फील बेटर इति किल पृच्छति शरीरं सम्यक् अस्ति इति पृच्छति वा अस्तु इतः परं मीमांसा शास्त्रीय प्रमेयं किञ्चित् आगच्छति पश्यामः तस्माद् अनवद्यं शक्तिः पदार्थः कल्पनीयः इत्युक्तम् इतः परं दृष्टग्रहणेनैव प्रतीतिमात्रग्रहात् श्रौतस्यापि ग्रहणे सिद्धे श्रुतार्थापत्तेः प्रमाणग्राहिणीत्वेन दृष्टार्थापत्तितः वैलक्षण्यम् उपपादयितुं श्रुतग्रहणम् तत्र दृष्टश्रुतो वा इति भाष्यम् अर्थापत्तिरपि दृष्टश्रुतो वा अर्थः इति उक्तं किल तत्र दृष्टग्रहणमेव अलं श्रुतः इति किमर्थम् उक्तं श्रुतः इति किमर्थम् उक्तम् इति चेत् अत्र भाट्टस्य प्राभाकरस्य च मतभेदः तत्र श्रुतार्थापत्तिः दृष्टार्थापत्तितः विलक्षणा इति दृष्ट इति शब्दः वर्तते किल दृष्ट नाम प्रमाणसिद्धः इत्यर्थः दृष्ट इत्यस्य प्रत्यक्षः इत्यर्थः नास्ति तत्र अद्वैतिभिः दृश्यत्वम् इति उच्यते किल दृश्यत्वं नाम प्रत्यक्षविषयत्वम् इति नार्थः वृत्तिविषयत्वं वृत्तिव्याप्यत्वम् इत्यर्थः वृत्तिस्तु प्रत्यक्षमपि भवितुमर्हति अनुमानमपि भवितुमर्हति उपमानमपि भवितुमर्हति एवं किल तद्वत् अत्र एते वदन्ति दृष्टः इति शब्दः एव सर्वं गृह्णाति किल शाब्दबोधविषयमपि गृह्णाति किल तर्हि श्रुतो वा इति किमर्थम् उक्तम् इति चेत् तत्र वदति वार्तिकमपि वर्तते दृष्टः पञ्चभिरपि अस्मात्
भेदे नोक्ता श्रुतोद्भवा प्रमाणग्राहिणीत्वेन यस्मात् पूर्वविलक्षणा इति तत्र प्रमाणग्राहिणीत्वेन इति पंक्तिरस्ति। दृष्टशब्दः सर्वाणि प्रमाणानि तत्र गृह्णाति। अस्तु प्रकृतं पश्यामः। श्रौतस्यापि ग्रहणे सिद्धे श्रुतार्थापत्तेः प्रमाणग्राहिणीत्वेन दृष्टार्थापत्तितः वैलक्षण्यम् उपपादयितुं श्रुतग्रहणम् इति। तथा हि तत्र प्राभाकरमते श्रुतार्थापत्तिः नास्ति। प्राभाकरमते अपूर्वं श्रुतेन कल्प्यते इति नास्ति। भाट्टमते एव श्रुतेन यागनिष्ठेन स्वर्गसाधनत्वेन अपूर्वं कल्प्यते इति अस्ति। श्रुतार्थापत्तिः श्रुतस्य यागनिष्ठ स्वर्गसाधनत्वस्य अन्यथा अनुपत्य किं कल्प्यते? अपूर्वं कल्प्यते भाट्टमते। प्राभाकरमते अपूर्व कल्पनार्थम् अर्थापत्तिर्नापेक्षिता। अपूर्वं तु शास्त्रार्थः वाक्यार्थः लिङ्गर्थः एव अपूर्वम्। अपूर्वं वाक्यार्थः इति किल ते वदन्ति। तेषां मते अपूर्वं तु न कल्प्यते। तत्र उदाहरणं वदति स्वमते। लोके तावत् द्वारं द्वारम् इत्यादिषु संपूर्ण अर्थ प्रतिपादनाय संव्रियताम् इत्यादि शब्दान्तरं श्रुत शब्दैक वाक्यत्वेन कल्प्यते। द्वारं द्वारम् इत्युक्तवान्, संव्रियताम् इति एकं पदं कल्प्यते, शब्दान्तरं कल्प्यते। तथा वेदेपि विश्वजिता यजेत इत्यत्र स्वर्गकामः इति शब्दः कल्प्यते अथवा स्वर्गार्थम् इति वा कल्प्यते इति। येनैव शब्देन श्रुतशब्द एकवाक्यभूतेन परिपूर्णार्थाभिधानं सम्पद्यते वाक्यं तदेव हृदयम् आनीय श्रुतेन सह मेलयित्वा परिपूर्णाद् वाक्याद् वाक्यार्थ प्रतीयते। भवति वा न वा? लोके द्वारं द्वारम् इत्युक्तवान्। संव्रियताम् इति शब्दाध्याहारः कर्तव्यः। वेदेपि विश्वजिता यजेत इत्युक्तं। तत्र स्वर्गार्थम् इति वा स्वर्गकामः इति वा कश्चन शब्दः कल्पनीयः। श्रुतशब्द एकवाक्यभूतेन श्रुतशब्दः स्वर्गकामो विश्वजिता यजेत इति। अध्याहृत शब्दः स्वर्गकामः इति शब्दः। तेन एकवाक्यता लभ्यते। श्रुत शब्द एकवाक्यभूतेन तेन स्वर्गकाम शब्देन परिपूर्णार्थ अभिधानं संपद्यते। परिपूर्ण अर्थाभिधानं संपद्यते। वाक्यमिति योजनीय। संपद्यते वाक्यं तदेव हृदयम् आनीय श्रुतेन सह क्षन्तव्यम्। अन्यथा उक्तम्। येन शब्देन स्वर्गकाम शब्देन श्रुतशब्द एकवाक्यभूतेन श्रुतशब्देन सह एकवाक्यभूतः शब्दः स्वर्गकाम शब्दः तेन शब्देन परिपूर्णार्थाभिधानं सम्पद्यते। नाम स्वर्गकाम शब्दः एकवाक्यभूतश्चेदेव परिपूर्ण अर्थाभिधानं भवति। अतः तदेव हृदयमानीय सम्पद्यते वाक्यं। तदेव हृदयमानीय स्वर्गकाम शब्दं हृदये आनीय मेलयित्वा श्रुतेन सह मेलयित्वा विश्वजिता यजेत इति श्रुतेन वाक्येन सह मेलयित्वा परिपूर्णं क्रियते। तदनन्तरं वाक्याद् वाक्यार्थ प्रतीयते। सम्यक् अस्ति किल? वाक्याद् वाक्यार्थ प्रतीयते। यस् शब्दः श्रुतशब्दैकवाक्यभूतः भवति, यस् शब्दः श्रुतशब्दैकवाक्यभूतः भवति चेत् वाक्यार्थः सम्पूर्णः भविष्यति। स शब्दः हृदये आनीयते। हृदये आनीयते नाम हृदयं तादु मांसपिण्डः तत्र आनीयते इति नार्थः। स्मृत्वा इत्यर्थः। तं शब्दं स्मृत्वा इत्यर्थः। स्वान्तं हृन् मानसं मनः। हृत् नाम मनः, हृदयं नाम मांसपिण्डः। तत्र हृदयमानीयते व्यवहारः वर्तते। अस्य हृदयं बहु शुद्धम् इति वदन्ति किल? हृदयं कथं शुद्धं भवति? हृदये वस्तुतः हृदये शुद्धिः न भवति। तत्र बहूनि
बहवः क्लेशाः सन्ति। अस्तु, तत्र लोके वेदे च एवम् अध्याहारः दृष्टो वा? वेदे अन्यत्र पश्यन्तु, शौर्यं चरुं निर्वपेत् ब्रह्मवर्चस कामः इति वर्तते। तत्र इति कर्तव्यता प्रतिपादक शब्दः न श्रूयते। कर्तव्यस्य इति कर्तव्यता, इति कर्तव्यता प्रतिपादकः शब्दः न श्रूयते। इति कर्तव्यता प्रतिपादक शब्द श्रवणात् अपूर्णेषु तत्प्रतिपादक शब्दापेक्षया तत्र इति कर्तव्यता प्रतिपादक शब्दः न श्रूयते। न श्रूयते इति कृत्वा अपूर्णेषु तत्प्रतिपादक शब्दापेक्षया चोदनालिङ्गोपस्थापितस्य आग्नेय विधेः इति कर्तव्यता नाम कर्तव्यस्य इति कर्तव्यता अङ्गानि अंगानि अंगानां प्रतिपादकः शब्दः तत्र नास्ति। तत्र शौर्यं चरुं निर्वपेत् ब्रह्मवर्चस कामः इत्यत्र अंगानि न बोधितानि। तर्हि किं कर्तव्यम्? अंगानि न बोध्यन्ते चेत् भावना विशिष्टा बोधयितुं न शक्यते। अंशत्रय विशिष्टा भावना साध्य साधन इति कर्तव्यता रूप अंशत्रय विशिष्टा भावना अपूर्णेषु तत्प्रतिपादक शब्दापेक्षया चोदनालिङ्गोपस्थापितस्य आग्नेय विधेः किं कर्तव्यम्? अपूर्णेषु तत्प्रतिपादक शब्दापेक्षा वर्तते। तर्हि किं स्वर्गकामः इतिवत् अत्र अत्र शब्दः कश्चन योजनीयः वर्तते। चोदनालिङ्ग उपस्थापितस्य आग्नेय विधेः त्र्यंशस्य नाम शौर्यं चरुं निरपेत् ब्रह्मवर्चस कामः इत्यस्ति। निर्वपेत् इत्यस्ति चोदना, तत्र लिङ्गम् अस्ति। चोदना नाम चोदना च उपदेशश्च विधिश्च एकार्थवाचिनः। विधिवाक्यं, विधिवाक्ये किञ्चित् लिङ्गम् अस्ति। किं लिङ्गम् अस्ति? विधिवाक्ये किञ्चित् लिङ्गम् अस्ति। विधिवाक्ये किं लिङ्गम् अस्ति इति चेत् विधिवाक्ये निर्वपेद् इत्यस्ति। औषधद्रव्यकत्वं ज्ञायते। शौर्यं चरुम् इत्यस्ति किल, चरुर्नाम ओदनः। ओदनः तत्र किं केन क्रियते? औषधद्रव्येण क्रियते। औषधद्रव्यं नाम व्रीहि, व्रीह्यादयः। औषधद्रव्यकत्वम् अत्र विधिवाक्ये ज्ञायते। तथा औषधद्रव्यक यागः कः भवितुमर्हति? प्रकृतिः चेत् आग्नेय पुरोडाशयागः। पुरोडाशोऽपि औषधद्रव्यकः। व्रीहिभिः क्रियते, यवैः क्रियते। औषधद्रव्यकत्वं सादृश्यम् अस्ति वा? अनन्तरं निर्वपति इत्यस्ति। तेन चोदनालिङ्गेन उपस्थापितः आग्नेयः, आग्नेयः चोदनालिङ्गेन उपस्थापितः। आग्नेय विधिः चोदनालिङ्गेन उपस्थापितः। चोदनावाक्ये यत् लिङ्गं चिह्नम् अस्ति तेन चिह्नेन आग्नेय विधिः उपस्थापितः वर्तते। सरि, आग्नेय विधिः उपस्थापितः। तत्र उपकारः अंगानि यानि भवन्ति तानि अत्र स्वीकर्तव्यानि इत्यर्थः। तत्र अंगानि नोक्तानि चेत् किं कुर्मः? कस्यचित् गृहे भोजनार्थं गच्छामः, स एव अन्यत्र भोजनार्थं गच्छति चेत् तत्र सः विधिः अंगविशिष्टो यदि न भवति तर्हि किं कुर्मः? तदर्थं वाक्यमस्ति त्र्यंशस्य इति। तत्र अंशत्रयमपि वर्तते, इति कर्तव्यता अपि वर्तते, साध्यं साधनम् अपि वर्तते। साध्य साधन अंश प्रतिपादक भागौ अनपेक्षितत्वात् अनादृत्य शौर्यं चरुं निरपेत् ब्रह्मवर्चस कामः इत्यत्र साध्य भागः अस्ति अत्रैव। आग्नेयवाक्ये यः साध्य भागः वर्तते स्वर्गः इति त्यज्यते। अनन्तरं साधन भागः यः वर्तते आग्नेययागः साधनं, सोऽपि भागः त्यज्यते। अत्र शौर्ययागः वर्तते। यस्तृतीयः अंशः इत्थं भावः थमोः प्रकारवाचित्वात् केन प्रकारेण कर्तव्यम् इति प्रश्ने कः प्रकारविशेषः? सः इष्टि किल अन्वाधानादि ब्राह्मण तर्पण पर्यन्तः इति उच्यते। अग्नि अन्वाधानादिः ब्राह्मण तर्पणान्तः विध्यन्तत्वेन परिकल्पितः, तस्य विध्यन्तः इति नाम।
विध्यन्तः इति नाम अयं सर्वोऽपि भागः तस्य वाचको यः शब्दः आग्नेयवत् इति सः अत्र वाक्यशेषत्वेन कल्प्यते। तत्र विश्वजिता यजेत इत्यत्र स्वर्गकामः इति पदम् अध्याह्रियते। अत्र शौर्यं चरु निरपेद इत्यत्र शौर्यं चरु निरपेद इत्यत्र आग्नेयवत् इति कल्प्यते। अथवा मीमांसा शास्त्रीयं प्रमेयमिदम् अत एव मया शनैः शनैः उच्यते। तत्र आग्नेयादिवत् इत्यस्ति। मया तु एतत् स्थलानुरोधेन उक्तं। शौर्यवाक्यं मनसि निधाय आग्नेयवत् इत्युक्तं। सामान्यतः तु आग्नेयादिवत् इति ग्रन्थकारः उक्तवान्। अन्यत्र तु आग्नेयः न भवति किल। उदाहरणं वदामः, आग्नेयं पयः इति विकृतियागः वर्तते। तत्र तु ऐन्द्रवत् इति वक्तव्यं। तस्य प्रकृतिः ऐन्द्रयागः। अस्तु, इदानीं विध्यन्तत्वेन परिकल्पितः तस्य वाचको यः शब्दः आग्नेयादिवत् इति सः वाक्यशेषत्वेन कल्प्यते। आग्नेयादिवत् इति कल्पना वस्तुतः नास्ति। आग्नेयवत् विशिष्य कल्पना कर्तव्या। यतः प्रकृतिः एक एव भवितुमर्हति किल इति तत्र वदति। पश्यन्तु, झटित्येव किमर्थम् एवं कल्पना कर्तव्या शब्दस्य। किन्तु यः आग्नेयविध्यन्तः, विध्यन्तो नाम इति कर्तव्यता, तस्यैव व्यवहितस्य अपि चोदनालिङ्गबलोपस्थापितस्य विकृतिविधिना सः एकवाक्यता मात्रम् अर्थापत्या कल्प्यते। तत्र एवम् उच्यते। तदेव उच्यते भो। अथवा किम् अक्लुप्तेन आग्नेयादिवत् शब्देन कल्पितेन आग्नेयवत् मया प्रकृतिरीत्या आग्नेयवत् इत्युच्यते। आग्नेयादिवत् तत्र आग्नेयवत् इति शब्दः न कल्पनीयः। अयं शब्दः भवता चिन्तनीयः, चिन्तयित्वा कल्पनीयः। तर्हि न कल्प्यते, तर्हि उपकाराः कथम् आगच्छेयुः, अङ्गानि कथम् आगच्छेयुः इति चेत् एव आग्नेयविध्यन्तः, आग्नेययागस्य यानि अङ्गानि सन्ति तानि सर्वाणि अत्र आगच्छन्ति। तस्यैव व्यवहितस्यापि चोदनालिङ्गबलोपस्थापितस्य विकृतिविधिना सह एकवाक्यता मात्रम् शौर्यं चरु निरपेद ब्रह्मवर्तसकामः इति वर्तते। तत्र भावना प्रथमतः पृच्छति, किं भावयेत्? ब्रह्मवर्चसं भावयेत्। समाधानं केन भावयेत्? शौर्ययागेन भावयेत्। सूर्यदेवता चरु विशिष्ट यागेन भावयेत्। कथं भावयेत् इत्युक्तौ तत्र अत्र किमपि नास्ति, परन्तु आग्नेयवाक्यसन्निधाने इति कर्तव्यताः उक्ताः किल, ताः सर्वाः अपि इति कर्तव्यताः अत्र आनीयन्ते। तर्हि प्रश्नः भवति, यत्र यत्र इति कर्तव्यता उक्ता सा सर्वापि इति कर्तव्यता अन्यत्र नीयते चेत् व्यवस्था का भवति चेत् अर्थापत्या नीयते, अर्थापत्या आनीयते। अन्यत्र तु आवश्यकता नास्ति। ऐन्द्रयागः वर्तते अथवा अन्यः यागः वर्तते, तस्य प्रकरणे सोमयागः वर्तते, तस्य इति कर्तव्यताः न सन्ति इति न, इति कर्तव्यताः सन्ति। पशुयागः वर्तते, तस्य इति कर्तव्यता अस्ति। तत्र इदं कार्यं न कुर्मः। यत्र इति कर्तव्यता नास्ति तत्र अन्यत्र वर्तमान इति कर्तव्यता अत्र आनयामः, कल्पयामः। तत्र तु कल्पयामः, यत्र नास्ति अन्यस्मात् आनेतुं शक्यते इति चेत् पशुयागस्य इति कर्तव्यता अत्र कुतः नानीयते? शौर्ययागे, शौर्ययागे पशुयागस्य या इति कर्तव्यता कुतः नानीयते इति चेत् चोदना लिङ्गबलोपस्थापितस्य इति पङ्क्ति। तदर्थं व्यवहितस्यापि चोदनालिङ्गबलेन उपस्थापितस्य इति कर्तव्यता विशेषस्य इति कर्तव्यता समूहस्य विकृतिविधिना सह एकवाक्यत्वम् अर्थापत्या कल्प्यते। सा इति कर्तव्यता तत्र तत्रैव वर्तते। अत्र तु यागः पूर्णः न भविष्यति इति कर्तव्यतां विना लोके उदाहरणम् उक्तं किल आपदेवीये। किमुक्तं? कुठारेण छिन्द्यात् इत्युक्तौ उद्यम्य निपात्य इति कर्तव्यता इति। न ह्ययम् अनुषङ्गः येन व्यवहितस्य न स्यादिति व्यवायान्नानुषज्येत इति सूत्रम्।
अयम् अनुषङ्गः इति नास्ति। व्यवधानं भवति चेत् अनुषङ्गो न भवति। व्यवधानं तावत् अनुषङ्गः न भवति। मण्डूकप्लुतिः इत्यस्ति किल, मण्डूकप्लुतिः व्याकरणे एव वर्तते, अन्यत्र तु नास्ति। मण्डूकप्लुत्या तत्र वर्तमानं पदम् अत्र वर्तते इति वैयाकरणः वदन्ति वा न वा? परन्तु तत्र मण्डूकप्लुतिः बहुविधा वर्तते। कदाचित् मण्डूकः एकं सूत्रं त्यक्त्वा अन्यत्र आगच्छति, कदाचित् सप्तसूत्राण्यपि अतीत्य आगच्छति, तद् वैयाकरणमतम्। अस्तु, व्यवहित व्यवायान्नानुषज्येत इति जैमिनिसूत्रम्। अतः अतिदेशस्तु अयं व्यवहितस्यापि कथञ्चित् उपस्थानात् उपपन्न एव अयम् अतिदेशः। भवद्भिः इदं ज्ञातव्यम्, अतिदेशः इति शब्दस्य अर्थवर्णनकाले वाक्यपरतया अर्थवर्णनं कृतं सप्तमाध्याये। अतिदेशो नाम प्रापकं सादृश्यप्रमाणेन इति कर्तव्यता समर्पकं वाक्यम् इति उक्तमस्ति। परन्तु ग्रन्थकारः अत्र द्विधा वदति। प्रथमतः आग्नेयवत् इति अधिदेश वाक्यमेव प्रदर्शितवान् इति। अनन्तरं किं वदति, आग्नेयवत् इति न मया न कल्प्यते, तत्र वर्तमानाः इति कर्तव्यता अत्र आनीयन्ते इति उक्तवान्। तदानीम् अधिदेशः वाक्यरूपः नास्ति, न तत्र वर्तमानाः पदार्थाः नाम अङ्गानि अत्र अतिदिश्यन्ते। तत्र अतिदिश्यन्ते एते पदार्थाः अत्र आनीयन्ते। तथा च वक्ष्यति, विध्यन्तो वा प्रकृतिवच्चोदनायां प्रवर्तेत इति सूत्रं। विध्यन्तो वा प्रकृतिवत् चोदनायां प्रवर्तेत। विध्यन्तः इति कर्तव्यता समूहः प्रकृतिवत् प्रकृतौ इव चोदनायां प्रवर्तेत। अत्र विविधौ शौर्ययागविधौ प्रवर्तेत। विध्यन्त इति प्रधानवर्जितं समस्तमेव पौरोडाशिकं काण्डम् अभिधीयते इति भाष्यकारः। इदं वाक्यं बहुवारं मया कण्ठस्थीक्रियते, विस्मर्यते। विध्यन्त शब्द, विध्यन्तः विद्यादिः इति शब्दद्वयम् अस्ति। तद्वतो विद्यादिवत् इति ब्रह्मसूत्रं। तत्र विद्यादि शब्दस्य अर्थः तत्र शाङ्करभाष्य व्याख्याने किमस्ति, रत्नप्रभा, रत्नप्रभायां विवृतं वर्तते। अत्र विध्यन्त इति प्रधानविधिवर्जितं समस्तमेव पौरोडाशिकं काण्डम् अभिधीयते। विद्यन्तो नाम कः इति भाष्यकारः वदति, प्रधानविधिवर्जितं प्रधानविधिः विद्यन्तपदेन न वक्तव्यः। तद्व्यतिरिक्तं सर्वं समस्तमेव पौरोडाशिकं काण्डं, पुरोडाशसम्बन्धी पदार्थजातं सर्वं व्रीहीन् अवहन्ति, तण्डुलान् पिनष्टि, पुरोडाशं श्रपयति, सर्वम् आगच्छति। नन्वेवं शास्त्रादिदेश अङ्गीकरणे दशमाद्य विरोधः स्यात् ऊहबाधयोश्च सिद्धिः। शास्त्रादिदेशः भवता यदि स्वीक्रियते, शास्त्रादिदेशः प्रथमतः उक्तः किल, शास्त्रमेव अतिदिश्यते इति। शास्त्रमेव यदि अतिदिश्यते, मम कश्चन संशयः अत्र वर्तते। मम संशयः अस्ति, मया उक्तः अर्थः सम्यक् वा इति। प्रथमपक्षः आग्नेयवत् इति कल्पनं, द्वितीयपक्षः मया कथम् उक्तः, तत्रत्याः पदार्थाः अङ्गानि अत्र आगच्छन्ति इति मया उक्तं। तथैव विध्यन्तः तत्र आगच्छति इति पङ्क्तिरपि वर्तते। परन्तु तथा मया अर्थवर्णनं यत् कृतं तद् अयुक्तम्, अशुद्धम् इति भाति। कुतः एवम् अभिप्रायः एतेषां, विध्यन्तः अत्र आगच्छति इत्यस्ति, इति कर्तव्यता आगच्छति इति नार्थः। इति कर्तव्यता बोधकशास्त्रम् आगच्छति इत्यर्थः। वदामि, प्रथमपक्षे आग्नेयवत् इत्युक्तं, तर्हि आग्नेयवत् इति कल्पनेन आग्नेये वर्तमानाः पदार्थाः सर्वेपि इति कर्तव्यता सर्वाः अपि आगताः प्रथमपक्षे। द्वितीयपक्षे आग्नेयवत् इति न कल्प्यते, परन्तु
आग्नेययागे इति कर्तव्यता बोधकानि अंगबोधकानि यानि शास्त्राणि तानि शास्त्राणि अत्र आनीयन्ते। तैः शास्त्रैः सह अस्य शौर्यं च निरपेत् ब्रह्मवर्चसकाम इति वाक्यस्य एकवाक्यता उच्यते। एकवाक्यता उच्यते इत्येव अर्थवर्णनं कर्तव्यं मम। तदानीमपि संशयः आसीत्। प्रथमं किमुक्तं तर्हि अङ्गानि आनीयन्ते। प्रथमं तावत् अङ्गानि आनीयन्ते इति उक्तम्। आग्नेयवति इति कल्प्यते। मया अङ्गानि आनीयन्ते शास्त्रं नागच्छति। शास्त्रार्थः अङ्गजातं तद् आगच्छति इति मया उक्तं। तथा न वक्तव्यम् इति। उभयत्रापि शास्त्रमेव उभयत्रापि, परन्तु प्रथमपक्षे आग्नेयवति इति कल्पना भवति, एकस्य पदस्य कल्पना। अनन्तरम् अत्र पार्श्विकबोधेन वा येन केनापि प्रकारेण पुनः अत्र अङ्गानि आनेतव्यानि। एवम् अङ्गानि आनेतव्यानि, परन्तु द्वितीयपक्षे क्लेशो नास्ति। अयं क्लेशो नास्ति। तत्र वर्तमानानि शास्त्राण्येव अत्र आनीयन्ते। अत एव सः उक्तवान् व्यवधानम् अस्ति चेत् तच्छास्त्रं व्यवधानम् अस्ति चेत् तच्छास्त्रम् अत्र कथम् आगच्छेत् इति चेत् अनुषङ्गः मया नोच्यते, अधिदेशः उच्यते इत्युक्तम्। नन्वेवं शास्त्रादिदेश अङ्गीकरणे शास्त्रादिदेशः यदि भवता स्वीक्रियते तथा सति दशमाद्य विरोधः भवति इति। तत्र दशमाध्याये प्रथमाधिकरणे शास्त्रस्य अतिदेशः नोक्तः। तत्र इति कर्तव्यतानामेव अतिदेशः इत्युक्तम्। विस्तरेण तत्र खण्डदेवाचार्येण दशमाध्यायस्य प्रथमपादे प्रथमाधिकरणे अतिदेशः कीदृशः भवति, पदार्थानाम् अतिदेशो वा उपकारस्य अतिदेशः, उपकारपृष्ठभावेन पदार्थानाम् अतिदेशः चेत् अतिदेशद्वयं वा, उपकारविशिष्टपदार्थानाम् अतिदेशो वा इत्यादिकं बहु विचारितं वर्तते दशमाध्यायस्य प्रथमपादे। तत्र दशमाद्य विरोधः भवति। शास्त्रादिदेशः तेन नोक्तः, इति कर्तव्यतानामेव अतिदेशः तेन उक्तः वर्तते, तेन नाम ग्रन्थकारेण। अनन्तरम् ऊहबाधयोश्च असिद्धिः। यदि शास्त्रमेव अतिदिश्यते तर्हि ऊहः बाधश्च कथं भवति? ऊहः कदा भवति इति चेत् ऊहः कदा भवति? अत्र अनन्वितत्वं भवति चेत् सूर्याय इति ऊहः क्रियते। अत्र अनन्वयः भवति चेत् बाधो भवति, एवं किल? यदि शास्त्रस्यैव अतिदेशः स्वीक्रियते, यथा शास्त्रं कर्तव्यमस्ति। अग्नये जुष्टं निर्वपामि इति शास्त्रम् अधिदिश्यते चेत् तथैव वक्तव्यम्। अरे तत्र सूर्ययागे अग्नये जुष्टम् इति कथम् अन्वेति इति न प्रष्टव्यं। शास्त्रं वदति अग्नये जुष्टं निर्वपामि इति वक्तव्यं। बाधोऽपि न भवति, ऊहो न भवति चेत् बाधोऽपि न भवति। बाधः कथं प्रत्याम्नानात् अर्थलोपात् बाधः उच्यते। शास्त्रमेव अत्र आगच्छति चेत् शास्त्रम् अस्माभिः अन्यथयितुं वा बाधितुं वा न शक्यते। अवगम्यते वा? तत्र सुवर्णमाशेषु किमुच्यते, क्रिस्टलशब्दितेषु अवघातः न भवति, प्रयोजनं नास्ति इति वक्तव्यम् अस्माभिः। प्रयोजनम् अस्ति वा नास्ति वा कः पृष्टवान्? शास्त्रम् अत्र आगतमस्ति, अस्माभिः अनुष्ठातव्यमस्ति। तदेव वदति भवेदेवं यदि यथाश्रुतमेव व्रीहीनवहन्ति इति वाक्यं, यथाश्रुतमेव व्रीहीनवहन्ति इति वाक्यं विकृतिं नीत्वा तस्य यथा संभवं विकृतिविधिना सह एकवाक्यता परिकल्प्येत। भवतः प्रश्नः समीचीनः। कदा भवति अयं दोषः? व्रीहीनवहन्ति इति वाक्यमस्ति, यथाश्रुतं वाक्यं, तद्वाक्यं विकृतिं प्रति नीयते। तत्र व्रीहीनवहन्ति अस्ति, व्रीहीन सौर्ययागे अवघातः कर्तव्यः। व्रीहीनवहन्ति अस्ति, सौर्ययागे अवघातः कर्तव्यः। तत्र सौर्ययागे अवघातः कर्तुं शक्यते। क्रिस्टलं श्रपयति इत्यत्र क्रिस्टल नाम सुवर्णखण्डः, सुवर्णमाशा, तस्य अवघातेन किमपि प्रयोजनं नास्ति। तर्हि किं कर्तव्यम् इति चेत् शास्त्रम् आगतमस्ति, विषयः आगतश्चेत् चिन्ता कर्तुं शक्यते। शास्त्रम् आगतमस्ति, एकवाक्यता परिकल्पिता भवति। व्रीहीनवहन्ति इति वाक्यं क्रिस्टलवाक्येन सह एकवाक्यतां प्रतिपद्यते इति चेत् तथा। यदि तथा क्रियते तत्र क्रिस्टलचरौ व्रीहिशब्दस्य हविर्लक्षणार्थत्वायोगात् इदं तु उपादयति वैयर्थ्यम्। अहं श्वः वदामि वा? समाधानं समीचीनं भवति।
अत्यन्तं सूक्ष्मप्रमेयमिदं सः वदामि समाधानं